मूकपञ्चशती 13 to 16, 13th one. आम्रतरुमूलवसतेः आदिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवम् आम्नाय रहस्यमन्तरवलम्बे. 14th. अधिकाञ्चि परमयोगिभिः आदिमपरपीठसीम्नि दृश्येण अनुबद्धं मम मानसम् अरुणिम सर्वस्वसम्प्रदायेन. 15. अंकितशङ्करदेहाम् अंकुरितो रोजकङ्कणा श्लेषैः अधिकाञ्चि नित्यतरुणीम् अद्राक्षं काञ्चिदद्भुतां बालाम्. 16. मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धुजीवकान्तिम् उषा. आम्रतरुमूलवसतेः आदिमपुरुषस्य नयन पीयूषम् आरब्धयौवनोत्सवम् आम्नाय रहस्यमन्तरवलम्बे. अधिकाञ्चि परमयोगिभिः आदिमपरपीठसीम्नि दृश्येण अनुबद्धं मम मानसम् अरुणिम सर्वस्वसम्प्रदायेन. अंकितशङ्करदेहाम् अंकुरितो रोजकङ्कणा श्लेषैः अधिकाञ्चि नित्यतरुणीम् अद्राक्षं काञ्चिदद्भुतां बालाम्. मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धुजीवकान्तिम् उषा.